गच्छति हरिः ॐ यज्ञेन यज्ञमयजन्त देव सारिहनाकं महिमानः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः हरिः ॐ राजाधिराजाय प्रथैव साहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् काम कामाय मह्यं कामेश्वरो वै श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ स्वस्ति साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पार्वेष्ठ्यं राज्यं महाराज्यमाधिपत्यमयं समन्तपर्यायै स्यातः सर्वभौमः सर्वायुषः अन्तादात् परारधात पृथिव्यै समुद्रपर्यन्ताय एकराडिति तदव्यै षड्श्लोको विगतो मरुतः परिवेष्ठारो मरुतस्य वसन्द्रिः आविषितस्य कामप्रवे विश्वे देवाः सवासद इति विश्वाता चक्षुरुता विश्वातो मुखो विश्वातो बाहुरुता विश्वातृपात सम्बाहुयान्धमति सम्प्रतत्रैर्द्याव भूमि जनयन् देव एकः हरिः ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् हरिः ॐ तदा पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् नानासुगन्धिपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्तं गृहाणान् परमेश्वरे मन्द्रपुष्पाञ्जलिं समर्पयामि यानि कानि च पापानि ज्ञातज्ञातकृतानि च तानि सर्वाणि नश्यन्ति प्रदक्षिणां पदे पदे त्वमेव माता च पिता त्वमेव बन्धु च सखा त्वमेव विद्या द्रविणां त्वमेव सर्वा